चक्षुते योगस्य पतमोरदस्य भाजे तेनः जतिर्वमातरः तस्मारङ्गमापवो यक्षक्षराय जन्मदा आपो जलहिताजनः उपचारिकस्नानं शुद्धोदकस्नानं समर्पयामि अत पञ्चामृतस्नानम् आप्याय स्वसमेतु ते विश्वदस्तो भवष्टियम् क्षीरेण स्नापयामि ओम आप्याय स्वसमेतु ते विश्वदस्तो भवष्टियम् भवावाचसङ्गते क्षीरेण स्नापयामि क्षीरस्नानान्तरं समर्पयामि क्षीरस्नानान्तरम् ओम ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। श्री उमारामलिंगेश्वर स्वामिने नमः। श्री कालभैरवस्वरूपाय नमो नमः। क्षीरस्नानं समर्पयामि क्षीरादकेन स्नापयामि क्षीरस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ओम दधिस्नानं तत्सवाजिनः सुरभिनोमुखाकरत्वन आयेतुं हितारसतो दधिना स्नापयामि दधिस्नानान्तरं समर्पयामि दधिस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि वस्य वितोत्पुना स्वच्छित्रेण पवित्रेण मसोचूरस्सरस्वभिः घृतेन स्नापयामि घृतस्नानः माध्वीर्नभन्त्वोषधेः मधुनक्तमुदोषिमतिमार्तिमहद्योरस्तु न पिता मधुमान्यो वनस्पतिर्मधुमागमस्तु सूर्यः माध्वीर्कान्द्राय सुभवेतनान्मेः स्वादुर्मित्राय वरुणाय वाजवे बृहस्पतिः मधुमामदाहाब्जः शर्करोदकेन स्नापयामि ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवपुतो दैशवे नमः नमस्ते स्तन्वने बाहुभ्यामुदते नमः यात इष शुभतमा शुभया याते रुद्र शिवा तनोरघोरापापकाशने तया नस्तन्वासन्तमया गिरिसन्तापिशागतेः यामिषुं गिरिसन्तास्पशे पुरुषं जगतो शिवेन वसुधा त्वा गिरिजाच्छावधामते यथा नः सर्वविद्यगत यक्षोषुमनाशतजातुधान्यः असव्यस्ताम्रोर्णपदबभ्रस्सु मङ्गलः ये क्षेमागं रुद्राग्निलग्रीवाविलोहितः उतैनं गोपादर्शन्नदर्शन्नतः आर्यः उतैनं विश्वाभूतानुदुष्टोपडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीरस्तैशवपराता भगवोपा अवदत्ते प्रायेण दुर्वान् रोहन्तु पुष्पनेः रदाश्च पुण्डरीकानि समुद्रस्य गृहाय मे हरिद्रास्नानं समर्पयामि हरिद्रादकस्नानं समर्पयामि ओम आजने च प्रायेण दुर्वान् रोहन्तु पुष्पनेः दिव्यं कामन्यां कामसम्भवं कुङ्कुमेनादश्चम्भोदश्चान्यं प्रयच्छ मे अलङ्कनार्थम् आभरणार्थं हरिद्रा कुङ्कुमोदकस्नानं समर्पयामि कुङ्कुमस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि अत भस्मोदकस्नानं भस्मोदकस्नानं समर्पयामि भस्मस्नानानन्तरं शुद्धोदकस्नानं सदर्शा नित्यपुष्टाङ्गरेजनेः ईश्वरीगं सर्वभूतानां तामियोपक्वये प्रियं गन्धोदकस्नानं समर्पयामि गन्धस्नानानन्तरं प्रयच्छ मे अलङ्कनार्थम् आभरणार्थं हरिद्रा कुङ्कुमोदकस्नानं समर्पयामि स्नानानन्तरं समर्पयामि